समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् तदा आधार यस्तेऽहं संवत्सरे महिमासं बभूव यस्ते माया अन्तरिक्षे महिमासं बभूव यस्ते दिवि सूर्ये महिमासं बभूव तस्मै ते महिम्ने प्रजापतये देवेभ्यः स्वाहा प्रजापतये स्वाहा देवेभ्यः अप्राणतो नेमिषतो माहित्वैकयुद्राजा जगतो बभूव यैष अस्य द्विपदश्च दुष्पदः तस्मै देवाय अभिषाः विधेम उपयामग्रेहे दोऽस्य प्रजापतये त्वाजुष्टं गृह्णाम्येषते योनिश्चन्द्रमास्ते महिमाम् यस्ते रात्रौ संवत्सरे महिमासं बभूव यस्ते पृथिव्यामग्नौ महिमासं बभूव यस्ते नक्षत्रेषु चन्द्रमासि महिमासं बभूव तस्मै ते महिम्ने प्रजापतये देवेभ्यः स्वाहा युञ्जन्ते परध्रमरुषञ्चरन्तं परेतस्थुषाः रोचन्ते रोचनादिवे युञ्जन्त्यस्य काम्याहरे विपक्षसारथे शोणाधृष्णोन् प्रवाहसा यत्पाथो अपो अगने गन्प्रियामिन्द्रस्य तन्वम् एतज्ञस्तोत्तरणेन पथा पुनरश्वमवर्तयासिनः वसावस्त्वाञ्जन्तो गायत्र नच्छन्दसा रुद्रास्त्वाञ्जन्तोभेनच्छन्दसा आदित्यास्त्वाञ्जन्तो जागते नच्छन्दसा भोर्भुवस्वर्लाजीन् छाचेन् गौये एतदन्नामत्तदेवा एतदन्नामध्य प्रजापते तस्वेदे काके चारदे गवस्विज्जायते पुनः यज्ञस्विद्धिमस्याभेषजङ्ख्यं वावपानं महत् सोत्याये काके चारदे चन्द्रमा जायते पुनः अग्निर्हिमस्याभेषजं भूमिरावपानं महत् स्वेदासेत् पूर्वजत्यज्ञस्वेदासे बृहद्वयाः स्वेदासेत् पिलिप्पिलाका स्वेदासेत् पिशङ्गिला गौरा आसेत् पूर्वजत्यरश्वा आसेत् बृहद्वयाः अवेरासेत् पिलिप्पिला रात्रेरासेत् पिशङ्गिला वायुष्वा पचतैरावत्वसेदग्रे वच्छागेः न्यग्रोधश्चमशल्मलिर्वृद्ध्या शेषस्य राजवृषा पद्भ्यश्चतुर्भिरेदगन् ब्रह्मा कृष्णश्च नो मधुनमोऽग्नये सज्ञशेतो रश्मिना रथः सज्ञशेतो रश्मिना हयाः सज्ञसेतो अप्स्वप्सुजा ब्रह्मा सोमा पुरोगवः स्वयं वा जज्ञस्तन्वं कल्पयस्व स्वयं यजस्व स्वयं जोषस्व महिमातेन्येन न सन्नशे नवा ओ एतन्रेयसे नरेष्यसि देवां विदेय पथिभिः सुगेभिः यत्र सद सुकृतो यत्र ते ययोस्तत्र त्वादेवस्वाविदादधातु अग्निः पशुरासेत्तेना यजन्दस एतल्लोकमजयद्यस्मिन् अग्नेः तते लोको भविष्यति तञ्जेष्यसि पिबैता अपः वायुः पशुरासेत्तेना यजन्दस एतल्लोकमजयद्यस्मिन् वायुः
तते लोको भविष्यति तञ्जेष्यसि पिबैता अपः सूर्यः पशुरासेत्तेन यजन्तस एतल्लोकमजयत्यस्मिन् सूर्यः तते लोको भविष्यति तञ्जेष्यसि पिबैता अपः प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा अम्बे अम्बिके बालिके नमः नयति कश्चन स सत्य स्वभद्रिकां कां पेलवासिने जनानां त्वा गणपतिज्ञ हवामहे प्रियाणां त्वा प्रियपतिज्ञ हवामहे निधीनां त्वा निधिपतिज्ञ हवामहे वसो मम आहमाजानि गर्भधमा त्वमाजासि गर्भधं ता उभौ चतुरः पदः सम्प्रसारयाव स्वर्गे लोके प्रोन्पाधां वृषा वाजिरेतो दधातु उपसद्या अवागुदब्धे समञ्चञ्चारया वृषन् यस्त्रीणाञ्जेव भोजनः यकासकौशकुन्तिकाः लगिति वञ्चते आहन्ति गभे पशो निगल्गलेति धारका यकोसकौशकुन्तक आहलगिति वञ्चते विवक्षत इव ते मुखमद्वार्यो मानस्तमभिभाषता माता च ते पिता च ते ग्रं वृक्षस्यारोहतः प्रतिलामे ते पिता गभे मुष्टिमातग्नसयत् माता च ते पिता च ते गृहे वृक्षस्य क्रीडतः विवक्षत इव ते मुखं ब्रह्मण्मा त्वं वदो बहो ऊर्ध्वमेनामुच्छ्रापय गिरो भारज्ञहरन्निव अथास्यै मध्यमे धताग्ते वादे पुनन्नेव ऊर्ध्वमेनमुच्छ्रयदाद्गिरो भारज्ञहरन्निव अथास्य मध्यमे चतुषीते वादे पुनन्नेव यदस्य अग्रहुभेद्या क्रुधोस्थूलमुपातसते मुष्का इदस्य यजतो गोशफेशकुलायेवा यद्देवासो ललामगुं प्रवेष्टिमि नमावेशः सघ्नादे दृश्यते नारे सत्यस्याक्षिभुवो यथा यद्धारिणो यवमत्तिन पुष्टं पशुमन्यते शूद्राय दर्यजारानपोषाय धनायते यद्धारिणो यवमत्तिन पुष्टं बहुमन्यते शूद्राय दर्याय जारो न पोषमनो मन्यते दधिक्रावणो अकार्षं जिष्णोरश्वस्य वाजिनः स्वरभिनो मुखाकरत्प्रणायोग्यहितारिषते गायत्रे त्रिष्टब्जगत्यनुष्टपङ्क्त्या सह बृहत्तुष्णिहा ककुप्सोचेभिष्टम्यन्तुत्वा महाद्विपदायाश्च दुष्पदास्त्रिपदायाश्च षट्पादाः निच्छन्दाया ससच्छन्दाशोचेभिः शम्यन्तुत्वा महानाम्यो देवत्यो विश्वा आशा प्रभोवरेः मैघेर्विद्युतो वाचस्वोचेभिः शम्यन्तुत्वा भार्यस्ते पत्न्यो लोमविचिन्वन्तु मनीषया देवानां पत्न्यो दिशस्वोचेभिः शम्यन्तुत्वा रजता हरेणे शेषायुजो युज्यन्ते कर्माभिः
अश्वस्य वाजिनस्त्वचिषिमाः शम्यन्तो शम्यन्ते वेदाङ्गयवमन्तो यवञ्चिद्यथा दान्त्यनुपूर्वं वियोया येषां कृणहे भोजनानि ये बर्हिष नमा उक्तिर्न जग्मुः कस्त्वाच्छतिकस्ताविषास्तिकस्य गात्राणि शम्यते कौतेशमिता कविः ऋतवस्तरतुथा पर्वशमितारो विशासतो संवत्सरस्य तेजसा समेभिः शम्यन्तु त्वा अर्धमासा परोज्ञमासा आज्यन्तो शम्यन्तः अहोरात्राणि मरुतो विलिष्टज्ञासोदयन्तो ते देव्याध्वर्यवस्पाच्छन्तो विचशासतो गात्राणि पर्वशस्ते शिमाः कृण्वन्तो शम्यन्ति योस्ते पृथिव्यन्तरिक्षं वायुश्छिद्रं प्रणातु ते सूर्यस्ते नक्षत्रे सह लोकं कृणोतु शत्रुया शन्ते परेभ्यो गात्रेभ्यः समस्तवरेभ्यः समस्तभ्यो मध्यभ्यः संवत्सु तन्वैतवा अश्वेदेके चारदेकवश्विद्यायते पुनः किज्ञस्विभीमस्य भेषजं किं वावपानं महत् सूर्य एकाके चारदे चन्द्रमा जायते पुनः अग्निर्हिमस्य भेषजं भूमिरावपानं महत् किज्ञस्वित्सूर्यसमञ्जातिः किज्ञसामुद्रसामग्नसराः किज्ञस्विः पृथिव्यै वर्षे यः कस्य मात्रा न वेद्यते ब्रह्मसूर्यसमञ्जातिर्द्यौ सामुद्रसामग्नसराः इन्द्रः पृथिव्यै वर्षे योऽन्वोऽस्तु मात्रा न वेद्यते पृच्छामि त्वाजितये देवसखयदि त्वमत्र मनसा जगन्था येषु विष्णुत्रिषु पदेष्टेष्टेषु विश्वम्भुवा नमाविवेश अभितेषु त्रिषु पदेष्वस्मियेषु विश्वम्भुवा नमाविवेश सद्यः पर्येमे पृथिवीमुदद्यामे केनाङ्गेन इवो अस्य पृष्ठं केष्वन्तः पुरुष आविवेशतान्यन्तः पुरुषे अर्पेतानि एतद्ब्रह्मण्युपवल्हामसि त्वा किज्ञस्मिन् प्रतिवोचास्यत्र पञ्चस्वन्तः पुरुष आविवेशतान्यन्तः पुरुषे अर्पेतानि एतत्पात्र प्रतिमन्वानो अश्विनमायया भुवस्युत्तरो मत् आस्वेदासेत् पूर्वतिथ्यः किज्ञस्वेदासेत् बृहद्वयाः कास्वेदासेत् पिलिप्पिला कास्वेदासेत् पिशङ्गिला यौरासेत् पूर्वचित्यरश्वा आसेत् बृहद्वयाः अवीरासेत् पिलिप्पिला रात्रेरासेत् पिशङ्गिला का ये मरे पिशङ्गिला का ये अंकुर पिशङ्गिला ये मास्कन्दामर्षति कयें पन्थां विसर्पते अजारे पिशङ्गिला श्वावित्कोरो पिशङ्गिला शश आस्कन्दामर्षत्यः पन्थां विसर्पते कत्यस्य विष्ठा कत्यक्षराणि कति होमास
कतिद्धा समिद्धः यज्ञस्य त्वा विदधा पृच्छमत्र कतिहोतारऋतुषो यजन्ते षडस्य विष्ठा शतमक्षराण्यशेतिर्होम समिधो हतिस्रः यज्ञस्य देवदधा प्रब्रवीमि सप्तहोतारऋतुषो यजन्ते ओ अस्य वेदभुवनस्य नाभ्यङ्को यावा पृथिवी अन्तरिक्षं तस्सौर्यस्य वेद बृहतो जनित्रङ्गो वेद चन्द्रमा संयतोऽद्याः वेदाहमस्य भुवनस्य नाभिं वेदद्यावा पृथिवी अन्तरिक्षं तस्सौर्यस्य वेद बृहतो जनित्रङ्गो वेद चन्द्रमा संयतोऽद्याः वेदाहमस्य भुवनस्य नाभिं वेदद्यावा पृथिवी अन्तरिक्षं वेदसौर्यस्य बृहतो जनित्रमथो वेद चन्द्रमा संयतोऽद्याः पृच्छामि त्वा परमन्तं पृथिव्याः पृच्छामि यत्र भुवनस्य नाभिः पृच्छामि त्वा वृष्णो अश्वस्य रेतः पृच्छामि वाचः परमं यो मा इयं वेदिः परो अन्तः पृथिव्या अयं यज्ञो भुवनस्य नाभिः अयज्ञ सोमो वृष्णो अश्वस्य रेतो ब्रह्मायं वाचः परमं यो मा शुभो स्वयंभोः प्रथमोऽन्तर्म हत्याहर्णवे दधेः गर्भमृत्युयं यतो जातः प्रजापतिः होता यक्षत्प्रजापतिज्ञ सोमस्य महिम्नः सुषतां पिबतो सोमज्ञ होतर्यजा प्रजापतेन त्वदेतान्यन्यो विश्वा रूपाणि परिता बभूव यत्तामास्तेजुहोमस्तन्नो अस्तु अयज्ञस्यामपतयोरयेण सह नः मुञ्चतु अगन्धसः यः सङ्ग्राममिति संग्रामं नयति समिति पशीयुधे यः पुष्टानि सकं सृजतीति संसृजति त्रयाणि स्तौमि इन्द्रं नाथितः जोहवीमि सह नः मुञ्चतु अगंहसः मन्वे मित्रा वरुणेति मित्रा वरुणा तस्य वित्तं सत्यौजसेति सत्य ओजसा दृगम्भनायम् उदेथे इति या राजानं सरथमिति सारथं याथः उग्रा ता नः मुञ्चतम् आगसहायः वा अमृतः ऋजुरश्मिरित्युर्जो रश्मिः सत्यधर्मेति सत्या धर्म मिथुचरन्तम् उपयातीत्युपायाति दूषयन् स्तौमि मित्रा वरुणेति मित्रा वरुणा नाथितः जोहवीमि तौ नः मुञ्चतम् आगसः वायोः सवितुः विदधानि मन्महे यौ आत्मन्वदित्या आत्मन्वत् विभृतः यौ च रक्षतः यौ विश्वस्य परिभू इति परिभू बभूवतुः तौ नः मुञ्चतम् आगसः उपेति श्रेष्ठ आह नः आशिषः देव आशिष इत्या आशिषः देवयोः धर्मे अस्थिरन् स्तौमि वायुं सवितारं नाथितः जोहवीमि तौ नः मुञ्चतम् आगसः रथीतमाविति रथीतमौ रथीनाम् अक्वे पूतये शुभं यमिष्ठौ सुयमेभिरिति सूयमेभिः अश्वैः ययोः वां देवौ देवेषु अनिशितमित्यनिशितम् ओजहातौ नः मुञ्चतम् आगसः यत् अयातम् वहतुं सूर्याया आह त्रिचक्रेणेति त्रिचक्रेण सकं सदमिति संसदम्
इच्छमानौ स्तौमि देवौ अश्विनौ नाथितः जोहवीमि तौ नः मुञ्चतम् आगसः मरुतां मन्वे अधीति नः ब्रुवन्तु प्रेति इमां वाचं विश्वां ववन्तु विश्वे आशून् हुवे सुयमानिति सूयमान् ऊतये ते नः मुञ्चन्तु येन सह दिग्मम् आयुधं पीडितं सहस्वत् दिव्यं शर्धः पृतनाथो जिष्णु स्तौमि देवान् मरुतः नाथितः जोहवीमि ते नः मुञ्चन्तु येन सह देवानां मन्वे अधीति नः ब्रुवन्तु प्रेति इमां वाचं विश्वा अवन्तु विश्वे आशून् हुवे सुयमानिति सूयमान् ऊतये ते नः मुञ्चन्तु येन सह यत् इदं मा अभिशोचतीत्यभिशोचति पौरुषेयेण दैव्येन स्तौमि विश्वान् देवान् नाथितः जोहवीमि ते नः मुञ्चन्तु येन सह अन्विति नः अद्य अनुमतिरित्यनुमतिः अन्विति इत् अनुमत इत्यनुमते त्वं वैश्वानरः नः ऊर्जा पृष्ठः दिवि ये इति अप्रथेताम् अमितेभिः ओजोभिरित्योजहाभिः ये इति प्रतिष्ठे इति प्रतिष्ठे अभवतां वसूनान् स्तौमि द्यावा पृथिवी इति द्यावा पृथिवी नाथितः जोहवीमि ते इति नः मुञ्चतम् अगंहसः पूर्वी इति ओदसी इति परिवः कृणोतं क्षेत्रस्य पत्नी इति अधीति नः ब्रूयातम् स्तौमि द्यावा पृथिवी इति द्यावा पृथिवी नाथितः जोहवीमि ते इति नः मुञ्चतम् अगंहसः यत् ते वयं पुरुषत्रेति पुरुषत्रायविष्ठा अविद्वागुंसः चकृमा कथचन आगः गृधि स्विति अस्मान् अदितेः अनागाः वीति एनागुंसि शिश्रथः विश्वक अग्ने यथा आहा तत् वसवः गौर्यं चित्पदि सीताम् अमुञ्चता यजत्राः एवास्वम् अस्मत् प्रेति मुञ्चामीति अगम्भः प्रेति अतारि अग्ने प्रतरामिति प्रातरां नः आयुः ॐ सावित्राणि जुहोति प्रसूत्या इति प्रसूत्यै चतुर्गृहीतेनेति चतुः गृहीतेन जुहोति चतुष्पाद इति चतुः पादः पशवः पशून् एव अवेति रुन्धे चतस्रः दिशः दिक्षु एव प्रतीति तिष्ठति छन्दागुंसि देवेभ्यः अपेति अक्रामन् नामः अभागानि हव्यं रक्ष्यामः इति तेभ्यः एतत् चतुर्गृहीतमिति चतुः गृहीतम् अधारयन् पुरोऽनुभाग्याय इति पुरः अनुभाग्यायै याज्यायै देवतायै वषट्कारायेति वषट्काराय यत् चतुर्गृहीतमिति चतुः गृहीतं जुहोति छन्दागुंसि एव तत् प्रीणाति तानि अस्य प्रीतानि देवेभ्यः हव्यं वहन्ति यं कामयेत पापीयान् स्यात् इति एकैकमित्येकम् एकं तस्य जुहुयात् आहुतिभिरित्याहुतिभिः एव एनम् अपेति गृह्णाति पापीयान् भवति यं कामयेत वसीयान् स्यात् इति सर्वाणि तस्य अनुद्रुत्येत्यनुद्रुत्य जुहुयात् आहुत्येत्याहुत्या एव एनम् अभीति क्रमयति वसीयान् भवति अथो इति यज्ञस्य एव एषा अभिक्रान्तिरित्यभिक्रान्तिः एति वै एषः यज्ञमुखादिति यज्ञमुखात् ऋद्ध्या आहायः अग्नेः देवतायाः एति अष्टौ एतानि सावित्राणि भवन्ति अष्टाक्षरेत्यष्टा अक्षरा
गायत्री गायत्रः अग्निः तेन एव यज्ञमुखादिति यज्ञमुखात् वृद्ध्याः अग्नेः देवतायै न एति अष्टौ सावित्राणि भवन्ति आहुतिरित्याहुतिः नवमी त्रिवृतमिति त्रिवृतम् एव यज्ञमुख इति यज्ञमुखेऽपीति यातयति यदि कामयेत छन्दागंसि यज्ञजशसेनेति यज्ञाजशसेन अर्पयेयम् इति ऋचम् अन्तमां कुर्यात् छन्दागंसि एव यज्ञजशसेनेति यज्ञाजशसेन अर्पयति यदि कामयेत यजमानम् यज्ञजशसेनेति यज्ञाजशसेन अर्पयेयम् इति यजुः अन्तमं कुर्यात् यजमानम् एव यज्ञजशसेनेति यज्ञाजशसेन अर्पयति ऋचा स्तोमं समिति अर्धय इति आह समृद्ध्या इति समृद्ध्यै चतुर्भिरिति चतुर्भिः अभ्रिम् एति दत्ते चत्वारि छन्दागंसि छन्दोभिरिति छन्दः भिः एव देवस्य त्वा सवितुः प्रसव इति प्रसवे इति आह प्रसूत्या इति प्रसूत्यै अग्निः देवेभ्यः निलायता सह वेणुं प्रेति अविशत् सह एताम् ऊतिम् अनुसमिति अचरत् यत् वेणोः सुशिरं सुशिरा अभ्रिः भवति सयोनित्वायेति सयोनित्वाय सह यत्र यत्रेति यत्र यत्र अवसत् तत् कृष्णम् अभवत् कल्माषी भवति रूपसमृद्ध्या इति रूपसमृद्ध्यै उभयतः क्ष्णूरित्युभयतः क्ष्णुः भवति इतः च अमुतः च अर्कस्य अवरुद्ध्या इत्यवरुद्ध्यै व्याममात्रीति व्याममात्री भवति एतावत् वै पुरुषे वीर्यम् वीर्यसंमितेति वीर्यसंमिता अपरिमितेत्यपरिमिता भवति अपरिमितस्येत्यपरिमितस्य अवरुद्ध्या इत्यवरुद्ध्यै व्यर्थमिति विरुद्धं वै एतत् यज्ञस्य यत् अयजुष्केणेत्ययजुः केन क्रियते इमाम् अगृह्णन् रशनामृतस्य इति अश्वाभिधानीमित्यश्व अभिधानीम् एति दत्ते यजुष्कृत्या इति यजुः कृत्यै यज्ञस्य समृद्ध्या इति समृद्ध्यै प्रतूर्तमिति प्रातूर्तं वाजिन् एति द्रवा इति अश्वम् अभीति दधाति रूपम् एव अस्य एतत् महिमानं व्याचष्ट इति वि आचष्टे युञ्जाथ अम्रासभं युवम् इति गर्दभम् असति एव गर्दभं प्रतीति स्थापयति तस्मात् अश्वात् गर्दभः असत्तर इत्यसत्तरः योगे योग इति योगे योगे तवस्तरमिति तवः तरम् इति आह योगे योग इति योगे योगे एव एनं युङ्क्ते बाजे बाज इति बाजे बाजे हवामहे इति आह अन्नं वै वाजः अन्नम् एव अवेति रुन्धे सखायः इन्द्रम् ऊतये इति आह इन्द्रियम् एव अवेति रुन्धे अग्निः देवेभ्यः निलायत तं प्रजापतिरिति प्रजापतिः अन्विति अविन्दत् प्राजापत्य इति प्राजापत्यः अश्वः अश्वेनासमिति भरति अनुविद्या इत्यनुविद्यै पापपस्य समिति पापपस्य सं वै एतत् क्रियते यत् श्रेयसा च पापीयसा च समानं कर्म कुर्वन्ति पापीयान् हि अश्वात् गर्दभः अश्वं पूर्वं नयन्ति पापवस्य सस्येति पापवस्य सस्य व्यावृत्या इति वि आवृत्यै तस्मात् श्रेयागं सं पापीयान् पश्चात् अन्विति एति बहुः वै भवतः भ्रातृव्यः भवति इव खलु वै एषः यः अग्निं छिनुते वज्री अश्वः
प्रतूर्वन्निति प्रातूर्वन् एति इहि अवक्रामन्नित्यवाक्रामन् अशस्तिः इति आह वज्रेण एव पाप्मानं भ्रातृव्यम् अतीति क्रामति रुद्रस्य गाणपत्यादिति गाणपत्यात् इति आह रौद्राः वै पशवः रुद्रात् एव पशून् निर्याच्येति निहीयाच्य आत्मने कर्म कुरुते पूष्णा सयुजेति सायुज सह इति आह पूषा वै अध्वनां सन्नेतेति सम्नेता समष्ट्या इति सम् अष्ट्यै पुरीशायतन इति पुरीशा आयतनः वै एषः यत् अग्निः अंगिरसः वै एतम् अग्रे देवतानां समिति अभरन् पृथिव्याः सधस्थादिति सधास्थात् अग्निं पुरीष्यम् अंगिरस्वत् अच्छा इहि इति आह सायतनमिति सा आयतनम् एव एनम् देवताभिः समिति भरति अग्निं पुरीष्यम् अंगिरस्वत् अच्छा इमः इति आह येन संगच्छत इति संगच्छते वाजम् एव अस्या वृङ्क्ते प्रजापतय इति प्रजापतये प्रतिप्रोच्येति प्रतिप्रोच्य अग्निः संभृत्य इति संभृत्यः इति आहुः इयं वै प्रजापतिरिति प्रजापतिः तस्य आह एतत् श्रोत्रम् यत् वल्मीकः अग्निं पुरीष्यम् अंगिरस्वत् भरिष्यामः इति वल्मीकवपामिति वल्मीकावपाम् उपेति तिष्ठते साक्षादिति सा अक्षात् एव प्रजापतय इति प्रजापतये प्रतिप्रोच्येति प्रतिप्रोच्य अग्निं समिति भरति अग्निं पुरीष्यम् अंगिरस्वत् भरामः इति आह येन संगच्छत इति संगच्छते वाजम् एव अस्या वृङ्क्ते अन्विति अग्निः उषसाम् अग्रम् अक्षत इति आह अनुख्यात्य इत्यनुख्यात्यै आगत्येत्य आगत्य वाजी अध्वनः आक्रम्येत्य आक्रम्य वाजिन् पृथिवीम् इति आह इच्छति एव एनम् पूर्वया विन्दति उत्तरयेत्युत्तरया द्वाभ्याम् एति क्रमयति प्रतिष्ठित्य इति प्रतिस्थित्यै अनुरूपाभ्यामित्यनुरूपाभ्याम् तस्मात् अनुरूपा इत्यनुरूपाः पशवः प्रेति जायन्ते द्यौः ते पृष्ठम् पृथिवी सधस्थमिति सधास्थम् इति आह एभ्यः वै एतम् लोकेभ्यः प्रजापतिरिति प्रजापतिः समिति ऐरयत् रूपम् एव अस्य एतत् महिमानम् व्याचष्ट इति वि आचष्टे वज्री वै एषः यत् अश्वः दद्भिरिति दत्भिः अन्यतो दद्भ्य इत्यन्यतो दत्भ्यः भूयान् लोमभिरिति लोमभिः उभयादद्भ्य इत्युभयादत्भ्यः यम् द्विष्यात् तम् अधस्पदमित्यधः पदम् ध्यायेत् वज्रेण एव एनम् स्तृणुते उदिति क्राम उदिति अक्रमीत् इति द्वाभ्याम् उदिति क्रमयति प्रतिष्ठित्य इति प्रतिस्थित्यै अनुरूपाभ्यामित्यनुरूपाभ्याम् तस्मात् अनुरूपा इत्यनुरूपाः पशवः प्रेति जायन्ते अपः उपेति स्पृशति यत्र वै आपः उपगच्छन्तीत्युपगच्छन्ति तत् ओषधयः प्रतीति तिष्ठन्ति ओषधीः प्रतितिष्ठन्तीरिति प्रतितिष्ठन्तीः पशवः अनुप्रतीति तिष्ठन्ति पशून् यज्ञः यज्ञम् यजमानः यजमानम् प्रजा इति प्राजाः
तस्मात् अपः उपेति सृजति प्रतिष्ठित्या इति प्रतिस्थित्यै यत् अध्वर्युः अनग्नौ आहुतिमित्याहुतिं जुहुयात् अन्धः अध्वर्युः स्यात् रक्षागुंसि यज्ञं हन्युः हिरण्यम् उपास्येत्युपास्य जुहोति अग्निवतीत्यग्निवती एव जुहोति न अन्धः अध्वर्युः भवति न यज्ञं रक्षागुंसि घन्ति जिघर्मि अग्निं मनसा घृतेन इति आह मनसा हि पुरुषः यज्ञम् अभिगच्छतीत्यभिगच्छति प्रतीक्ष्यन्तमिति प्रतीक्ष्यन्तं भुवनानि विश्वा इति आह सर्वं हि एषः प्रत्यङ्क्षेति पृथुं तिरश्च वयसा बृहन्तम् इति आह अल्पः हि एषः जातः महान् भवति व्यचिष्ठम् अन्नं रभसं विदानम् इति आह अन्नम् एव अस्मै स्वदयति सर्वम् अस्मै स्वदते यः एवं वेद एति त्वा जिघर्मि वचसा घृतेन इति आह तस्मात् यत् पुरुषः मनसा अभिगच्छतीत्यभिगच्छति तत् वाचा वदति अरक्षसा इति आह रक्षसाम् अपहत्या इत्यपहत्यै मर्यश्रीरिति मर्याश्रीः स्पृहयद्वर्ण इति स्पृहयत् वर्णः अग्निः इति आह अपचितिमित्यपचितिम् एव अस्मिन् दधाति अपचितिमानित्यपचितिमान् भवति यः एवं वेद मनसा तु वै ताम् आप्तुम् अर्हति याम् अध्वर्युः अनग्नौ आहुतिमित्याहुतिम् जुहोति मनस्वतीभ्यां जुहोति आहुत्योरित्याहुत्योः आप्त्यै द्वाभ्याम् प्रतिष्ठित्या इति प्रतिस्थित्यै यज्ञमुखे यज्ञमुख इति यज्ञमुखे यज्ञमुखे वै क्रियमाणे यज्ञं रक्षागुंसि जिघागुंसन्ति एतरिहि खलु वै एतत् यज्ञमुखमिति यज्ञमुखं यरिहि एनत् आहुतिरित्याहुतिः अश्नुते परीति लिखति रक्षसाम् अपहत्या इत्यपहत्यै तिसृभिरिति तिसृभिः परीति लिखति त्रिवृदिति त्रिवृत् वै अग्निः यावान् एव अग्निः तस्मात् रक्षागुंसि अपेति हन्ति गायत्र्या परीति लिखति तेजः वै गायत्री तेजसा एव एनं परीति गृह्णाति त्रिष्टुभा परीति लिखति इन्द्रियं वै त्रिष्टुक इन्द्रियेण एव एनं परीति गृह्णाति अनुष्टुभेत्यनुस्तुभा परीति लिखति अनुष्टुभिद्यनुस्तुप सर्वाणि छन्दागुंसि परिभूरिति परिभूः पर्याप्त्या इति परिआप्त्यै मध्यतः अनुष्टुभेत्यनुस्तुभा वाग् वै अनुष्टुभिद्यनुस्तुप तस्मात् मध्यतः वाचा वदामः गायत्र्या प्रथमया परीति लिखति अथ अनुष्टुभेत्यनुस्तुभा अथ त्रिष्टुभा तेजः वै गायत्री यज्ञः अनुष्टुगित्यनुस्तुक इन्द्रियं त्रिष्टुप तेजसा च एव इन्द्रियेण च उभयतः यज्ञं परीति गृह्णाति देवस्य त्वा सवितुः प्रसव इति प्रसवे इति खनति प्रसूत्या इति प्रसूत्यै अथो इति धूमम् एव एतेन जनयति ज्योतिष्मन्तं त्वा अग्ने सुप्रतीकमिति सुप्रतीकम् इति आह ज्योतिः एव एतेन जनयति सः अग्निः जातः प्रजा इति प्राजाः शुचा अर्पयत् तं देवाः अर्धर्चेनेत्यर्धर्चेन अशमयन् शिवं प्रजाभ्य इति प्राजाभ्यः अहिगं सन्तम् इति आह प्रजाभ्य इति प्राजाभ्यः एव एनं शमयति द्वाभ्यां खनति प्रतिष्ठित्या इति प्रतिस्थित्यै अपां पृष्ठम् असि इति
पुष्करपर्णमिति पुष्करपर्णम् एति हरति अपां वै एतत् पृष्ठं यत् पुष्करपर्णमिति पुष्करपर्णं रूपेण एव एनत् एति हरति पुष्करपर्णेनेति पुष्करपर्णेन समिति भरति योनिः वै अग्नेः पुष्करपर्णमिति पुष्करपर्णं स योनिमिति स योनिम् एव अग्निं समिति भरति कृष्णाजिनेनेति कृष्ण अजिनेन समिति भरति यज्ञः वै कृष्णाजिनमिति कृष्ण अजिनं यज्ञेन एव यज्ञं समिति भरति यत् ग्राम्याणां पशूनां शर्मणा संभरेदिति संभरेत् ग्राम्यान् पशून् शुचा अर्पयेत् कृष्णाजिनेनेति कृष्ण अजिनेन समिति भरति आरण्यान् एव पशून् शुचा अर्पयति तस्मात् समावत् पशूनां प्रजायमानानामिति प्रजायमानानाम् आरण्याः पशवः कनीयागुंसः शुचा हि ऋताः लोमतः समिति भरति अतः हि अस्य मेध्यं कृष्णाजिनमिति कृष्ण अजिनं च पुष्करपर्णमिति पुष्करपर्णं च समिति स्तृणाति इयं वै कृष्णाजिनमिति कृष्ण अजिनम् असौ पुष्करपर्णमिति पुष्करपर्णम् आभ्याम् एव एनम् उभयतः परीति गृह्णाति अग्निः देवेभ्यः निलायत तम् अथर्वा अन्विति अपश्यत् अथर्वा त्वा प्रथमः निरिति अमन्थत् अग्ने इति आहायः एव एनम् अन्वपश्यदित्यनो अपश्यत् तेन एव एनम् समिति भरति त्वाम् अग्ने पुष्करात् अधीति इति आह पुष्करपर्ण इति पुष्करपर्णे हि एनम् उपश्लितमित्युपश्लितम् अविन्दत् तम् ऊत्वा दध्यङ् ऋषिः इति आह दध्यङ् वै आथर्वणः तेजस्वी आसीत् तेजः एव अस्मिन् दधाति तम् ऊत्वा पाथ्यः वृषा इति आह पूर्वम् एव उदितम् उत्तरेणेत्युत्तरेण अभीति गृह्णाति संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयोपसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादपगस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
చౌవనము రాయలకు పెట్టని కోట అతివ చౌవనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప అతివ చౌవనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప కాంతకను చూపు మేఘంబులో పలి మెరుగు కాంతుని మనంబు చీకటి పాపను కాంతకను చూపు మేఘంబులో పలి మెరుగు కాంతుని మనంబు చీకటి పాపను ఇంటి చక్కని వదన మిందు బింబము విభుని వంతకను దోయి కలువల చొక్కజేయ ఇంటి చక్కని వదన మిందు బింబము విభుని వంతకను దోయి కలువల చొక్కజేయ అతివ చౌవనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప అలివేణి ధమ్మిల్ల మంధకారపు భూమి కలికిరమణులకు నే కథమొసగను అలివేణి ధమ్మిల్ల మంధకారపు భూమి కలికిరమణులకు నే కథమొసగను పొలచికి ఆహువులు పువ్వు నీవెల కొనలు పొలసి ప్రాణేశువన పొలల తలబెనచ పొలతికి బాహువులు పువ్వు నీవెల కొనలు పొలసి ప్రాణేశువన పొలల తలబెనచ అతివ చౌవనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప పంకజానన రూపు బంగారులో నిక్కు వెంకటేశ్వరు సిరులు వెదజల్లగా పంకజానన రూపు బంగారులో నిక్కు వెంకటేశ్వరు సిరులు వెదజల్లగా చింక చూపుల చెలియ చేత మదనుని చేత ఇంకానకని మోహించజేయగను చింక చూపుల చెలియ చేత మదనుని చేత ఓం చతస్రభిరితి చతస్రభిః సమితి భరతే చత్వారి ఛందాగుంసి ఛందోభిరితి ఛందఃభిః एव गायत्रीभिः ब्राह्मणस्य गायत्रः हि ब्राह्मणः
त्रिष्टुक्भिरिति त्रिष्टुक्भिः राजन्यस्य त्रैष्टुभः हि राजन्यः यं कामयेत वसीयान् स्यात् इति उभयीभिः तस्यासमिति भरेत् तेजः च एव अस्मै इन्द्रियं च समीचि इति दधाति अष्टाभिः समिति भरति अष्टाक्षरेत्यष्टा अक्षरा गायत्री गायत्रः अग्निः यावान् एव अग्निः तं समिति भरति सीदा होतः इति आह देवता आह एव अस्मै समिति साधयति नीति होता इति मनुष्यान् समिति सीदस्व इति वयागुंसि जनिष्व हि जेन्यः अग्रे अह्नाम् इति आह देवमनुष्यानिति देव मनुष्यान् एव अस्मै सगुंसन्नानिति संसन्नान् प्रेति जनयति क्रूरम् इव वै अस्याः एतत् करोति यत् खनति अपः उपेति सृजति आपः वै शान्ताः शान्ताभिः एव अस्यै शुचं शमयति समिति ते वायुः मातरिश्वा दधातु इति आह प्राण इति प्राणः वै वायुः प्राणेनेति प्राणेन एव अस्यै प्राणमिति प्राणं समिति दधाति समिति ते वायुः इति आह तस्मात् वायुप्रच्युतेति वायुप्रच्युता दिवः पृष्टिः ईर्ते तस्मै च देवी वषट् अस्तु यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा